मूत्रवः श्रोतदुष्टि लक्षण प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति तद्यथा अतिसृष्टमतिबद्धं प्रकुपितमल्पाल्पमवीक्ष्णं वां बहलं सशूलं मूत्रयन्तं दृष्ट्वा मूत्रवाहन्यस्य श्रोतांसि प्रदुष्टानीति विद्यात्. Charaka Vimana 5th chapter. If you split this particular shloka, प्रदुष्टानां तु खलु येषाम् इदं विशेष विज्ञानं भवति तद् यथा अतिसृष्टम् अतिबद्धं प्रकुपितम् अल्प अल्पम् अभीक्ष्णं वा बहलं सशूलं मूत्रयन्तं दृष्ट्वा मूत्रवाहानि अस्य श्रोतांसि प्रदुष्टानि इति विद्यात्.